परमात्मने नमः अथ पञ्चदशो अध्यायः श्री भगवान वाच ऊर्ध्वमूलमदः शाखा मसवत्तं प्राहुरभयं छन्दांसि यस्य पर्णानि यस्तं वेद स वेद वेद अधस्य चूर्धं प्रसितास्य तस्य साग गुणप्रवद्धा विषया प्रवाल अधश्च मूलाण्यनुसन्ततानि कर्मानुबन्धेन मनुष्यलोके नारूपमस्येह ततोपलभ्यते नान्तो न चार्थं न च सम्प्रतिष्ठा असवात्थमेनं शिवरूढमूल मसङ्गसत्रेण दृढेन जित्वा ततः पदं तत्परिमार्गतभयं यस्मिन् गतानानि वर्तन्ते भूय तमेव चाध्यं परसम्प्रवद्ये यतः प्रवृत्ति प्रसिता पुराणि निर्माणि मोहाजितसाङ्गदोषा आध्यात्मनित्याभिनिवृत्तिकाम नन्दैर्विमुक्ता सुखदुःखसङ्गे गच्छान्ति मूढा पद्मा वयं तत् न तद्भासयते सूर्यो न शशाङ्को न पावक यद् गत्वा न निवर्तन्ते तद्धामं परमं मम ममैवांसौ जीवलोके जीवभूतः सनातन मनः शीर्षाणि इन्द्राणि प्राकृष्टानि कर्षति शरीरं यदवापनोति यच्चाभ्युत्क्रमति सुरा गृहीत्वैतानि संयाति वायुर्गन्धानि वासय सूत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठायमनिष्ठायं विषयानुपसेवते उत्प्रामादामिष्टं वापे भुञ्जानं वा गुणान्वितम् मूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यदन्तो योगनश्चयनं पश्यं तातिमन्निवसितं यदन्तोपकृतात्मानो नयनं पश्यं चेतसा यदादित्यदं तेजो जगद्भासयते अखिल यश्चन्द्रवसि यच्चागनो तत्तेजो विद्धि मामक कामाविश्य च भूतानि धार्यम्यहमोजसा पुषणामि चौषधि सर्वा सोमभूत्वारसात्मक अहं वैश्व नरो भूत्वा प्राणिनां देहिमर्जिता प्राणापानसमायुक्ता पचामान्यं च दुर्विधं सर्वस्य चाहं हृदि सान्निविष्टो मतः स्मतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव विद्यो वेदान्तकृतवेदविदेव च द्वाभिमौ पुरुषौ लोके चराचाक्षरेव च चरः सर्वाणि भूतानि कोटैश्चोच्चरुच्यते उत्तमः पुरुषस्त्वन्य परमात्मृत्युदाहित यो लोकत्रयमाविश्य बिभर्तव्य ईश्वर यस्माच्छर्मतीतोऽहं मच्छरादपि चोत्तम तोऽस्मि लोके वेदे च प्रहितः पुरुषोत्तमं यो मामेव सम्मूढो जानाति पुरुषोत्तमं स सर्विद्भवति वां सर्वभावेन भारत इति गुह्यतं शास्त्रो मिदमुक्तं मयानः एतदुद्ध्वा बुद्धिमानस्य कृतिकृतयश्च भारत ॐ पूर्णमिदः पूर्णिदं पूर्णात् पूर्णमदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते पञ्चदशोऽध्यायः समाप्तम्।